भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति ॐ तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञवदये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषज शन्नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ पूर्व उच्छरित एवं गुण विशेषण विशिष्टायाम् अस्यां शुभ माध्याह्निक शुभ संदर्भे मम पुत्रीं प्रिया नाम्नीं कन्यां वराय निकु नामधेयस्य वराय अस्मिन् शुभमुहूर्ते मम पितामह प्रपितामहानाम् आशीर्वाद प्राप्तिद्वारा जीवने सुख शांति समृद्धि अर्थम कन्यादान कर्मं करिष्ये। ओम कन्या कनक संपन्नां सर्व आभरण भूषितां भास्यामि शंभवे तुभ्यं शिवलोकं जिगीषया। ओम कन्यां कनक संपन्नां सर्व आभरण भूषितां दास्यामि शंभवे तुभ्यं शिवलोकं जिगीषया। कन्यां कनक संपन्नां सर्व आभरण भूषितां दास्यामि शंभवे तुभ्यं शिव प्रीति कराय च। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः। अद्भुत संबोधः पृथिव्यैरसा आच्चां विश्वकर्मणः समवर्ततादि तस्यात्वस्था विदधूपमेते तत्पुरुषस्य विश्वमाजानमग्रेः वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतय भवते नान्यपन्था विद्यते यदाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् प्रीतीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आतपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवाग्रे तदब्रवन् यस्त्वैवं ब्राह्मणो विद्यात्
अस्य देव असन्वसे विष्टते लक्ष्मीश्च पत्न्योः अहोरात्रे